हरे श्रीनिवास। आकीर्णे नखराजिकान्तिविभवैः आकीर्णे नखराजिकान्तिविभवैः उद्यत्सुधा वैभवैः उद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे गिरिजानाथाङ्घ्रिसौधान्तरे आकीर्णे नखराजिकान्तिविभवैः उद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनी शम्भुध्यानवसन्तसङ्गिनी हृदारामेघजीर्णच्छदाः हृदारामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्चटाविलसिताः स्रस्ता भक्तिलताच्चटाविलसिताः पुण्यप्रवाळाश्रिताः पुण्यप्रवाळाश्रिताः दीप्यन्ते गुणकोरका दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना जपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः संवित्फलाभ्युन्नतिः शम्भुध्यानवसन्तसङ्गिनी हृदारामेघजीर्णच्छदाः स्रस्ता भक्तिलताच्चटाविलसिताः पुण्यप्रवाळाश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत् स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं सद्वासनाविष्कृतं शम्भुध्यानसरोवरं शम्भुध्यानसरोवरं व्रजमनोहंसावतंसस्थिरं व्रजमनोहंसावतंसस्थिरं किङ्क्षुद्राश्रयपल्वलभ्रमणा किङ्क्षुद्राश्रयपल्वलभ्रमणा सञ्जातश्रमं प्राप्स्यसि
सञ्जातश्रमं प्राप्स्यसि नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं शम्भुध्यानसरोवरं व्रजमनोहंसावतंसस्थिरं किङ्क्षुद्राश्रयपल्वलभ्रमणा सञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नुमुपेत्य भक्तिलतिका स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे नित्याभीष्टफलप्रदा भवतु मे सत्कर्मसंवर्धिता सत्कर्मसंवर्धिता आनन्दामृतपूरिता हरपदाम्भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्मसंवर्धिता सन्ध्यारम्भविजृम्भितं सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेमभ्रमराभिराममसकृत् सप्रेमभ्रमराभिराममसकृत् सद्वासनाशोभितं सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गम् शिवालिङ्गितं शिवालिङ्गितम् सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेमभ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितम् हरे श्रीनिवास।